उपहासप्रवृत्तिः। कलापुरे सीतारामनामकः कश्चित् आसीत्। कदाचित् विकारनामकः सीतारामस्य कश्चित् बन्धुः तस्य गृहम् आगतवान्। विकारः सर्वदा बालान् रोदयन् आनन्दम् अनुभवति स्म। सीतारामस्य 10 वर्षीयः पौत्रः शेखरः। चित्रलेखने तस्य महती आसक्तिः आसीत्। एकदा शेखरः एकस्य अश्वस्य चित्रं लिखित्वा विकाराय प्रदर्शितवान्। तदा विकारः चित्रं दृष्ट्वा "किं भोः, भवान् गर्दभस्य चित्रं लिखितवान्?" इति उक्तवान्। उच्चैः हसितवान् च। तदा तत्र स्थिताः प्रतिवेशिनः बालाः अपि उच्चैः हसितवन्तः। एतस्मात् शेखरस्य अवमानः अभवत्। विकारः पुनरपि शेखरम् उपहसन् उक्तवान्, "अश्वं लेखितुम् उद्युक्तः भवान् गर्दभं लिखितवान्। एवं तर्हि गर्दभः एव लेखनीयः चेत् किं करणीयम्? अश्वस्य चित्रस्य लेखनार्थं प्रयत्नः करणीयः भवता, ज्ञातं ननु?" इति। एतस्मात् बालाः पुनः अपि हसितवन्तः। तदा विकारः इतोपि अधिकम् उत्साहं प्राप्य, "इतः परं भवान् यस्य कस्यापि चित्रस्य लेखनात् पूर्वं मह्यं दर्शयतु। अहं चित्रलेखनार्थं भवतः मार्गदर्शनं करिष्यामि" इति उक्तवान्। एतादृशवचनानि श्रुत्वा शेखरः अवमानेन चित्रं स्वीकृत्य प्रसिद्धचित्रकारस्य चन्द्रकान्तस्य गृहं गतवान्। चित्रलेखनार्थं सः शेखराय प्रोत्साहं ददाति स्म। शेखरेण उक्तं सर्वं श्रुत्वा चन्द्रकान्तः तेन लिखितं चित्रम् अपि दृष्ट्वा, "भवान् पूर्वं यादृशं लिखति स्म ततोपि उत्तमं चित्रं लिखितवान् अस्ति एतत् सन्दर्भे। परन्तु भवान् त्वरया सर्वं कार्यं करोति। सर्वाः अपि विद्याः श्रद्धया पठनीयाः। भवान् यदि श्रद्धया पठितुम् इच्छति तर्हि अहं भवन्तं चित्रकलां बोधयिष्यामि" इति। शेखरः ततः आरभ्य श्रद्धया एकाग्रतया च चन्द्रकान्तात् चित्रलेखाम् अभ्यस्तवान्। दिने दिने सः चित्रलेखने प्रगतिं प्राप्तवान्। परन्तु विकारः तस्य चित्रेषु सर्वदा दोषान् एव पश्यति स्म। "मया लिखितं चित्रं विकारः न इच्छति, अतः खेदः मम" इति निरुत्साहेन कदाचित् चन्द्रकान्तम् उक्तवान् शेखरः। चन्द्रकान्तः क्षणं विचिन्त्य एकं चित्रं लिखित्वा शेखराय दत्त्वा उक्तवान्, "मया एव एतत् लिखितम् इति उक्त्वा भवान् एतत् चित्रं विकाराय दर्शयतु। तत्र यत् प्रवर्तिष्यते तत् मां वदतु च" इति। शेखरः तत् चित्रं दृष्टवान्। तत् गदाधारिणः भीमसेनस्य चित्रम् आसीत्। चित्रं तु अत्यन्तं सुन्दरम् आसीत्। तत् चित्रं यदा विकाराय सः दर्शितवान् तदा विकारः, "आञ्जनेयस्य चित्रलेखने प्रवृत्तः भवान् जाम्बवतः चित्रं लिखितवान् अस्ति" इति वदन् उपहासं कृतवान्। "एतद् भीमसेनस्य चित्रमस्ति" इति शेखरः मन्दस्वरेण उक्तवान्। तदा विकारः उच्चैः हसन्, "भवान् एकस्य युगस्य चित्रं लेखितुम् इच्छति, किन्तु अन्यस्य युगस्य एव चित्रं लिखितं भवति" इति उक्तवान्। एतस्मात् खिन्नः शेखरः चन्द्रकान्तस्य समीपं गत्वा प्रवृत्तं सर्वं निवेद्य,
भवान् अपि चित्रं लेखितुं न जानाति, अतः एव अहमपि चित्रकलायां निपुणः न अभवम् इति उक्तवान्। तदा चन्द्रकान्तः हसन्, वत्स, अलम् अन्यथा चिन्तनेन। वस्तुतः तु विकारस्य स्वभावः एव विकृतः इति भाति। तस्य अन्यव्यवहाराः कथं भवन्ति इति पृष्टवान्। सः मासद्वयतः अस्माकं गृहे एव अस्ति। सर्वेषां द्वारा स्वकार्यं कारयति। इतोपि एषः न प्रतिगतवान् खलु इति गृहे सर्वे खेदम् अनुभवन्तः सन्ति इति उक्तवान् शेखरः। एवं तर्हि इदानीं किं करणीयम् इति मया ज्ञातम्। अहम् एकं चित्रं लिखित्वा दास्यामि। यदा विकारेण सह गृहसदस्याः सर्वे भवन्ति, तदा तम् एकं विहाय अन्येभ्यः सर्वेभ्यः चित्रं दर्शयतु। तदा स्वयमेव अपमाननम् अनुभविष्यति विकारः इति उक्त्वा तत्क्षणे एव एकं चित्रं लिखित्वा शेखराय दत्तवान् चन्द्रकान्तः। शेखरः चित्रं स्वीकृत्य गृहं गत्वा यथा चन्द्रकान्तेन उक्तं तथा एव कृतवान्। तत् चित्रं दृष्टवान् शेखरस्य पितामहः उक्तवान्, एषः वराहः इति। पितामह्या उक्तं, एषः वृषभः इति। पिता गर्दभः इति, माता शुनकः इति, अन्यः कश्चित् शृगालः इति उक्तवन्तः। एतत् सर्वं दृष्ट्वा विकारः उत्साहेन मह्यम् अपि दर्शयतु इति वदन् चित्रं स्वीकृतवान्। चित्रं दृष्टवतः विकारस्य मुखे महत् परिवर्तनं जातम्, यतः तत् चित्रं विकारस्य एव आसीत्। तत्र लोपः किञ्चिदपि न आसीत्। सीतारामपरिवारजनाः मम विषये कियतीं जुगुप्सां प्राप्तवन्तः सन्ति इति विकारः अवगतवान्। तं भावं प्रदर्शयितुं विकारेण एव अवकाशः कल्पितः आसीत्। यदा शेखरः चित्रं लिखित्वा प्रदर्शयति स्म, तदा विकारः उपहसति स्म। इदानीं विकारस्य चित्रं दृष्टवन्तः गृहसदस्याः अपि तथा एव कृतवन्तः आसन्। स्वदोषं ज्ञात्वा विकारः लज्जाम् अनुभवन् तस्मिन् एव दिने स्वग्रामं प्रति गतवान्। एतस्मात् सन्तोषं प्राप्य शेखरस्य पितामहः उक्तवान्, शेखर, विकारस्य उपहासप्रवृत्तितः भवतः खेदः जातः स्यात्, किन्तु तेन यथा व्यवहृतं तथा व्यवहारतः अस्माकं तु लाभः एव जातः इति। अत्रान्तरे तत्र आगतः चन्द्रकान्तः प्रवृत्तं सर्वं ज्ञात्वा विकारस्य व्यवहारात् एषः शेखरः नितरां खिन्नः आसीत्। इदानीं सर्वं सुखान्तं जातम्। वस्तुतः शेखरः प्रतिभाशाली एव। योग्यः प्रोत्साहः दत्तः चेत् एषः श्रेष्ठः कलाकारः भविष्यति इत्यत्र नास्त्येव सन्देहः। एतादृशानां प्रयत्नं दृष्ट्वा कदापि उपहासः न करणीयः, प्रत्युत मधुरवचनैः प्रोत्साहनं करणीयम्। तदा एव प्रतिभा विकसिता भविष्यति इति उक्तवान्। तत्रत्याः सर्वे मौनसम्मत्या एतं विषयम् अङ्गीकृतवन्तः। तृप्तस्य शेखरस्य मुखे मन्दहासः उत्पन्नः। कथा समाप्ता।